सर्वभूतानां कामिहोपवेश्रियं नन्दं समर्पयामि पुष्पं पुष्पमालाम् ॐ कदीः प्रतिबोधर्वं पुष्पवतीः प्रसूवनीः अस्माभिव सर्वरीभिरुदः पारश्रमः पुष्पं पुष्पमालां समर्पयामि श्रीपुराणपुरुषोत्तमाय नमः हरिः ॐ श्रीशैले सदया पात्रं धीभक्त्यादिगुणाढवं यतीन्द्रं प्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां यो नित्यमच्युतपदां भुजयुग्मरुग्मव्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धो रामानुजस्य चरणौ शरणं प्रपद्ये माता पिता युवतयस्तनया विभूति सर्वं यदेव नियमेन वदन्वयानाम् आद्यस्य नः कुलपतेर्वकुलाभिरामम् श्रीमद्नरेन्द्रयुगलं प्रणमामि मूढा भूतं सरश्च महता भयभट्टनाथ श्रीभक्तिसारकुलशेखरयोगिवाहान् भक्तान् विरेणुपरकालयतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यं गुरुमुखमनजित्याग्रावेदानशेषान् नरपतिपरिवृत्तं शुल्कमादातु कामः स्वरुणकमलबन्धं रङ्गनाथस्य साक्षात् निजकुलतिलकं तं विष्णुचित्तं नमामि अस्मद्देशिकमस्मदीयपरमाचार्यानशेषान् गुरुं श्रीमल्लक्ष्मणयोगिपुङ्गवमहान् मुनिं यामुनं रामं पद्मविलोचनं मुनिवरं नाथं सठद्वेषिणं सेनेशं श्रियमिन्दिरासहचरं नारायणं संश्रये वेदान्तदेशिककटाक्षमिवेन्द्रभूतं कान्तोपयन्यमिनाकरुणैकमात्रं वत्सान्नवाय मनमस्यगुणैरुपेतं भक्त्या भजामि परमाधिभयङ्करार्यं साण्डिल्याभयवंशवारिधविभुं श्रीकोशले साचकम् विश्वक्सेन यतीन्द्रदेशिकपदं वन्दारविन्दाश्रितं स्वाचार्येषु यतो जगद्गुरुपरि श्रीरामनारायणे नित्यं सर्वमतिं जगद्गुरुवरं श्रीवासुदेवं भजे श्रीमत्कश्यपगोत्रलब्धजनुषं विद्याविभूषोन्नतं सर्वशास्त्रार्णवपारगामि विदुषां माल्यं मनोव्यश्रियं